वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः अद्य नवाह्निक महाभाष्ये प्रत्याहाराह्निके ऐवुन् सूत्रे वर्णानाम् एकत्व विचारः इति पाठ्यांशं प्रस्तौमि। अस्य पाठ्यांशस्य मुख्याः अंशाः वर्णसमाम्नायस्थस्य अकारस्य विवृतोपदेशः कर्तव्यः इत्युक्तम्। धात्वादिस्थस्य अकारस्यापि विवृतोपदेशः कर्तव्यः इत्यपि उक्तम्। एवं चेत् अनुवृत्तिनिर्देशे नाम यत्र साक्षात् वर्णाः निर्दिश्यन्ते न तु प्रत्याहाराः तादृशस्थले सवर्णग्राहकत्वं न स्यात् इति दोषः प्रदर्शितः। स च दोषः वर्णैकत्ववादिना वर्णानाम् एकत्वं स्वीकृत्य परिहृतः। तृतीयः अंशः यदि वर्णानाम् एकत्वं स्वीक्रियते तर्हि त्रयः दोषाः प्रसज्यन्ते इति एकदेशिना उक्तम्। के ते त्रयः दोषाः? अनुबन्धसङ्करः, एकाजनेकाज्ग्रहणेषु च अनुपपत्तिः, तृतीयः दोषः द्रव्यवच्चोपचाराः भवन्ति इति। एकत्ववादिना एते सर्वेपि दोषाः परिहृताः। अन्ते वर्णानाम् एकत्वं स्थापितं। यदि वर्णानाम् एकत्वं तर्हि अस्य च्वौ इत्यादौ अनुवृत्तिनिर्देशे सवर्ण अग्राहकत्वरूपदोषः नास्ति इति। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः। वर्णसमाम्नाये यः ऐवुन् सूत्रस्थः अकारः वर्तते सः विवृतप्रयत्नकः। एवमेव धातु प्रातिपदिकादिगतः यः अकारः वर्तते सोऽपि विवृतप्रयत्नकः इति पूर्वमुक्तम्। अत्र संशयः भवति। व्यक्तिपक्षः जातिपक्षः इति पक्षद्वयं वर्तते। वर्णसमाम्नाये यदि व्यक्तिपक्षः तदानीमेव वर्णानाम् आनन्त्येन भेदात् वर्णसमाम्नायस्थः अकारः भिन्नः, धात्वादिस्थः अकारः भिन्नः। अतः वर्णसमाम्नायस्थस्य अकारस्य विवृतत्व प्रतिज्ञानापेक्षया धात्वादिस्थस्यापि अकारस्य विवृतत्वं प्रतिज्ञेयम् इति। कस्मिन् पक्षे? व्यक्तिपक्षे। यदि वर्णसमाम्नाये व्यक्तिपक्षः स्वीक्रियेत तर्हि दोषाः प्रसज्यन्ते इति। तत्र दोषाः त्रयः दोषाः प्रदर्शिताः। एकत्ववादिना ते दोषाः परिहृताः। परन्तु कस्मिन् पक्षे? व्यक्तिपक्षे अस्य च्वौ इत्यादौ वर्णानाम् एकत्वं स्वीकृतं। तस्मिन् पक्षे दोषाः प्रदर्शिताः। ते दोषाः
परिहृताः। वर्णैकत्ववादिना अनुवृत्ति निर्देशे अस्य च्वौ इत्यादौ ये दोषाः अथवा यः सवर्ण अग्राहकत्वरूपः दोषः प्रदर्शितः सः दोषः वर्णानाम् एकत्वम् अंगीकृत्य परिहृतः। परन्तु वर्णानाम् एकत्वं कस्मिन् पक्षे? व्यक्तिस्फोट पक्षे। स्फोटः नित्यः एकश्च। स्फोटः नाम स्फुट्यते अर्थः अस्मादिति स्फोटः अर्थः। स्फुट्यते अनेनेति स्फोटः, तेन शब्दः उच्यते। नाम वाचकस्य शब्दस्य वाच्यस्य अर्थस्य च स्फोटत्वेन व्यवहारः वर्तते। एवञ्च एकत्ववादः कस्मिन् पक्षे? व्यक्तिस्फोटपक्षे। परन्तु एकत्वपक्षे केनचित् त्रयः दोषाः प्रदर्शिताः। अनुबन्धसङ्करः, एकाजनेकाज्ग्रहणेषु च अनुपपत्तिः, द्रव्यवच्च उपचाराः इति। एकत्ववादिना ज्ञापकादिना प्रथमः दोषः, सामिधेनि दृष्टान्तेन ऋषिसहस्रम् इति दृष्टान्तेन च द्वितीयः दोषः परिहृतः, द्रव्यवच्चोपचाराः इति तृतीयः दोषः लौकिकदृष्टान्तेन परिहृतः। एवं दोषत्रयं परिहृत्य अस्य च्वौ इत्यादौ सवर्ण अग्राहकत्वरूप दोषः नास्ति इति अन्ते सिद्धान्तितः। अत्र पक्षद्वयं वर्तते, व्यक्तिपक्षः जातिपक्षः। व्यक्तिपक्षः नाम तत्तद्व्यक्तीनां ग्रहणमेव वर्तते। जातिपक्षः इत्युक्तौ तत्तज्जात्यवच्छिन्नः यो यः वर्तते स सर्वोऽपि गृह्यते। जात्याक्रान्ताः सर्वेऽपि पदार्थाः गृह्यन्ते इति एवं रीत्या पक्षद्वयं वर्तते। परन्तु इतः पूर्वं वार्तिकद्वयं प्रस्तुतं किल। एकं वार्तिकं तावत् वर्णसमाम्नायस्थः अकारः विवृतप्रयत्नकः इति एकं वार्तिकम्। तदनन्तरं द्वितीयं वार्तिकं व्यक्तिपक्षम् अभिप्रेत्य वर्णसमाम्नायस्थः अकारः अन्य अकारापेक्षया भिन्नः भवति इति मनसि निधाय द्वितीयं वार्तिकं प्रवृत्तम्। किं तत् वार्तिकं? धात्वादिस्थोऽपि अकारः विवृतः नाम विवृतप्रयत्नकः इति। कस्मिन् पक्षे? व्यक्तिपक्षे। यदि वर्णसमाम्नाये व्यक्तिपक्षः स्वीक्रियेत तर्हि दोषाः प्रसज्यन्ते इति कश्चन आक्षिपति। यदि व्यक्तिपक्षः स्वीक्रियेत तर्हि इयं व्यक्तिः तद्व्यक्त्यपेक्षया भिन्ना भवति। वर्णसमाम्नायस्थः अकारः धात्वादिस्थः अकारः सर्वेषां भेदः वर्तते भवतु। सर्वोऽपि विवृतप्रयत्नकः इत्युक्तं तत्र चिन्ता नास्ति। परन्तु व्यक्तिपक्षे कुत्र भेदः उक्तः? तत्रानुवृत्तिनिर्देशे सवर्ण अग्रहणम् अनन्त्वात् इति।
తత్ర అనువృత్తి నిర్దేశే సవర్ణ అగ్రహణం తత్ర తచ్చబ్దేన వర్ణ సమామ్నాయస్థః అకారాదిః పరామృశ్యతే. అనువృత్తి నిర్దేశే అస్య పదస్య కో వార్థః? అనువృత్తి నిర్దేశః వృత్తిం అనుగత అనువృత్తిః. వృత్తిం అనుగతః అనువృత్తిః. వృత్తిః నామ కా? శాస్త్ర ప్రవృత్తిః. అనువృత్తిశ్చ అసౌ నిర్దేశశ్చ అనువృత్తి నిర్దేశః. నామ శాస్త్ర ప్రవృత్త్యర్థం నిర్దేశः సాక్షాత్ నిర్దేశः. ఉదాహరణార్థం ఇకో యణచి అకః సవర్ణే దీర్ఘః. తత్ర తత్ర స్థలేషు ప్రత్యాహార రూపేణ ప్రత్యాహారాంతర్గతతయా వర్ణాః నిర్దిష్టాః. తత్ర సాక్షాత్ వర్ణాః నైవ నిర్దిష్టాః. పరంతు అష్టాధ్యాయ్యాం కేషుచిత్ సూత్రేషు సాక్షాత్ వర్ణాః నిర్దిష్టాః. ఉదాహరణార్థం యస్యేతి చ యస్య ఇత్యనేన ఇకారః అకారః ఉభౌ వర్ణౌ నిర్దిష్టౌ. అస్యచ్వౌ అత్ర కేవలం అకారः నిర్దిష్టः. ఏషు స్థలేషు సవర్ణ అగ్రహణం నామ సవర్ణగ్రాహక సూత్రస్య ప్రవృత్తిః న స్యాత్ ఇది దోషः దర్శితः. కథమితి వివేచయామి. సవర్ణగ్రాహక సూత్రం కిం? అణుదిత్ సవర్ణస్య చ ప్రత్యయః. అవిధీయమానः అన్ స్వసవర్ణస్య గ్రాహకः భవతి. వర్ణసమామ్నాయస్థాః ఏ వర్ణాः వర్తంతే తే వర్ణాः అణాది ప్రత్యాహారైః గృహ్యంతే. తత్ర గ్రాహక సూత్రం ప్రవర్తతే. కథం ప్రవర్తతే తత్ర గ్రాహక సూత్రం ఇత్యుక్తౌ అకః సవర్ణే దీర్ఘః అక్ ఐవున్ రిలిక్ కకార చిహ్నం వర్తతే. ఇకో యణచి ఇక్ ప్రత్యాహారः ఎణపి ప్రత్యాహారः అజపి ప్రత్యాహారः. తత్ర సర్వత్ర కకారः చకారः నకారः ఏవం రూపేణ చిహ్నాని సంతి. తేన కిం జ్ఞాయతే? వర్ణసమామ్నాయగత ఏవ అయం వర్ణః ఇది ప్రత్యభిజ్ఞానం అస్మాకం జాయతే. సోయం ఇది ప్రత్యభిజ్ఞా. తేన తత్ర గ్రాహక సూత్రం ప్రవర్తతే. పరంతు అస్యచ్వౌ ఇత్యాదౌ అయం వర్ణసమామ్నాయగతః అకారः ఇది జ్ఞానాయ చిహ్నం కిమపి నాస్తి. యది చిహ్నం నాస్తి తర్హి గ్రాహక సూత్రస్య ప్రవృత్తిః న భవతి. కస్మిన్ పక్షే అయం దోషः ఉచ్యతే? వ్యక్తిపక్షే. అతః అస్యచ్వౌ ఇత్యాదౌ ప్రత్యభిజ్ఞానాభావేన గ్రాహక సూత్రస్య ప్రవృత్తిః న స్యాత్ ఇతి కేనచిత్ ఏకదేశినా దోషः ప్రదర్శితः. అయం దోషः పరిహ్రియతే. కుత్ర దోషः? అనువృత్తి నిర్దేశే దోషः. కుతః? సాక్షాత్ అకారः నిర్దిష్టः. తత్ర చిహ్నం కిమపి నాస్తి ప్రత్యభిజ్ఞాయ ఇతి. అయం దోషः
परिह्रियते वर्णैकत्ववादिना नाम वर्णानाम् एकत्वम् अंगीकृतम्। यदि वर्णानाम् एकत्वं तर्हि वर्ण समाम्नायस्थः अकारः अत्रत्यः अकारः एक एव भवति। यदि एकत्वं तर्हि अस्य च्वौ इत्यादौ दोषः नास्ति। एवञ्च अस्य च्वौ यस्य इति च इत्यादिषु साक्षात् यत्र वर्णाः निर्दिष्टाः तत्र ग्राहकसूत्रं प्रवर्तते एव। अतः अग्राहकत्वरूपदोषः नास्ति। एतावत् किं सिद्धं? वर्णानाम् एकत्वं सिद्धं। वर्णानाम् एकत्वम् उच्यते, व्यक्तिपक्षः उच्यते। व्यक्तिपक्षे वर्णानाम् आनन्त्यं किल? व्यक्तिपक्षः इत्युच्यते, वर्णानाम् एकत्वम् उच्यते। वर्णानाम् एकत्वं कस्मिन् पक्षे संगच्छते? वर्णैकत्ववादिनः अयम् अभिप्रायः। व्यक्तिस्फोटपक्षे वर्णानाम् एकत्वम् इति। स्फोटस्य विचारः अन्येषु पत्रेषु आगच्छति। तत्र विस्तृततया वर्तते। स्थालीपुलाकन्यायेन किञ्चित् वदामि। स्फोटः एव स्फोटः शब्दः स्फोटः इत्युच्यते। वैयाकरणमते अर्थोऽपि स्फोटः। नाम योऽयं बहिरिन्द्रियग्राह्यः वाचकः शब्दः इति अन्येषां मतं, नैयायिकादीनां मतं। वैयाकरणाः बहिरिन्द्रियग्राह्यस्य नाम श्रोत्रेन्द्रियग्राह्यस्य शब्दस्य वाचकत्वं नाङ्गीकुर्वन्ति। स च अनित्यः। आन्तरः कश्चन स्फोटः स्फोटात्मकः शब्दः वर्तते, स एव वाचकः। तेन यः अर्थः अभिधीयते सः अपि स्फोटपदेन उच्यते, तस्यापि नित्यत्वम् इति। नित्यत्ववादिनः शब्दस्य नित्यत्वम् अङ्गीकुर्वन्ति वैयाकरणाः। अयं स्फोटः व्यज्यते। केन व्यज्यते? योऽयं बहिरिन्द्रियग्राह्यः श्रोत्रेन्द्रियग्राह्यः शब्दः प्राकृतध्वनिः वर्तते, तेन अयम् आन्तरः स्फोटः व्यज्यते। तेन अर्थाभिधानम् इति। स च स्फोटः अष्टविधः भवति। वर्णस्फोटः, पदस्फोटः, एवं वाक्यस्फोटः, अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः, एवं त्रयः जातिस्फोटाः। एवं रीत्या अष्टौ स्फोटाः। व्यक्तिस्फोटम् अभिप्रेत्य अयम् एकत्ववादः प्रवृत्तः। वर्णानाम् एकत्वम् अंगीकृत्य व्यक्तिस्फोटे वर्णानाम् एकत्वम् अंगीकृत्य अनुवृत्तिनिर्देशे दोषः परिहृतः। एवं स्थिते कश्चन एकदेशी आक्षिपति वर्णानाम् एकत्वे दोषत्रयं भवति। के ते दोषाः? आद्यः दोषः, प्रथमः दोषः अनुबन्धसङ्करः। नाम अनुबन्धत्वप्रयुक्त कार्यसाङ्कर्यं भवेत् इति प्रथमः दोषः। द्वितीयः दोषः वर्णानाम् एकाजनेकाज्ग्रहणेषु अनुपपत्तिः इति द्वितीयः दोषः। तृतीयः दोषः द्रव्यवत् उपचाराः भवन्ति। उपचारः नाम व्यवहारः।
द्रव्यविषये यादृशाः व्यवहाराः तादृशाः व्यवहाराः अत्रापि भवेयुः इति वर्णानाम् एकत्वपक्षे त्रयः दोषाः प्रदर्शिताः। वर्णानाम् एकत्वे त्रयः दोषाः प्रदर्शिताः। त्रिषु दोषेषु अनुबन्धसङ्करः प्रथमः दोषः। अनुबन्धसङ्करः नाम अनुबन्धानां सङ्करः इति न, अनुबन्धत्वप्रयुक्तकार्याणां साङ्कर्यम् इति। उदाहरणं प्रदर्श्यते। कर्मण्यन् कर्मणि उपपदे धातोः अन्-प्रत्ययः विधीयते। उदाहरणं किं? कुम्भं करोति इति कुम्भकारः। अत्र अन्-प्रत्ययः नित् भवति। णत्वं किमर्थं कृतं? तस्य फलं वर्तते अचो इणिति। अजन्तस्य अङ्गस्य वृद्धिः स्यात् इति निति च प्रत्यये परे। कुम्भकारः। अन्यत् सूत्रं वर्तते आतोनुपसर्गे कः? आदन्तात् धातोः अनुपसर्गे कप्रत्ययः विधीयते। कप्रत्ययः। किमुदाहरणं? गोदः कम्बलदः गाः ददातीति गोदः। सोपसर्गः न। कर्मणि उपपदे आदन्तात् धातोः कप्रत्ययः। कित्वस्य फलं किम्? आतो लोप इति च अजाद्योः आर्धधातुकयोः किङिदिटोः परयोः आकारस्य लोपः विधीयते। इदानीं गोदा अ कित् प्रत्यय परत्वेन आकारस्य लोपे गोदः। नाम कर्मण्यन् अन् प्रत्यये णत्वं कृतम्। आतोनुपसर्गे कः? अत्र प्रत्यये कित्वं कृतम्। एवं रीत्या अन्यान्यपि सूत्राणि वर्तन्ते। चरेष्टः अधिकरणे उपपदे चरधातोः टप्रत्ययः विधीयते। टप्रत्ययः कुरुषु चरति। कुरुचरः। यदि स्त्रीत्वं विवक्ष्यते तर्हि टित्वात् टिड्ढानै इत्यादि सूत्रेण ङी प्रत्ययः प्रवर्तते। कुरुचरी। इदानीं कति प्रत्ययाः उक्ताः? त्रयः प्रत्ययाः। कर्मण्यन् अन् प्रत्ययः। आतोनुपसर्गे कः? कप्रत्ययः। चरेष्टः टप्रत्ययः। त्रिषु प्रत्ययेषु अकार एव शिष्यते। कप्रत्ययेपि अकारः, अन् प्रत्ययेपि अकारः, कप्रत्ययेपि अकारः। यदि वर्णानाम् एकत्वं स्यात् तर्हि अनुबन्धत्वप्रयुक्त कार्यसाङ्कर्यम् आपतेत्। नाम कप्रत्ययस्य गोदः इत्यत्र टित्वप्रयुक्त ङीबापत्तिः दोषः। वर्णानाम् एकत्वं। कप्रत्यये यः अकारः वर्तते तप्रत्ययेपि स एव अकारः। तप्रत्यये यः अकारः वर्तते अन् प्रत्ययेपि स एव अकारः। एवं रीत्या वर्णानाम् एकत्वे अनुबन्धत्वप्रयुक्तकार्यसाङ्कर्यम् आपद्येत इति प्रथमः दोषः प्रदर्शितः वर्णानाम् एकत्वस्वीकारे। द्वितीयः दोषः एकाजनेकाज्ग्रहणेषु च अनुपपत्तिः इति।
अर्थात वर्णानाम् एकत्वाङ्गीकारे अनुबन्धसङ्करः प्रथमः दोषः। एकाजनेकाज्ग्रहणेषु च अनुपपत्तिः इति द्वितीयः दोषः प्रदर्श्यते। एकाजनेकाज्ग्रहणेषु यत्र सूत्रे एकाच् इति पदं वर्तते, यत्र सूत्रे अनेकाच् नाम यत् सूत्रम् एकाच् घटितं भवति अथवा अनेकाच् घटितं भवति, तादृशसूत्रेण यद्यत् कार्यं विधीयते तत्र वर्णानाम् एकत्र स्वीकारे अनुपपत्ति प्रसंगः। कुत्र? किरिणा गिरिणा उदाहरणद्वयं पश्यामः। किरि शब्दात् तृतीया एकवचने टाप् प्रत्यये किरिणा अणत्वे किरिणा इति रूपं, गिरिणा इति। तत्र सावेकाचः तृतीयादिर्विभक्तिः इति उदात्तत्वविधायकम् अन्तोदात्तत्वविधायकं सूत्रम्। सावेकाचः सौ नाम सप्तमी बहुवचनं सुप्, तस्मिन् यः एकाच् वर्तते तस्य सावेकाचः परस्य तृतीयादिः विभक्तिः उदात्ता स्यात् इति। इदानीं किरिशब्दः गिरिशब्दः गिरिषु किरि इत्यत्र इकारद्वयं यद्यपि वर्तते तथापि वर्णानाम् एकत्वेन एकास्त्वात् उदात्तत्वं प्रसज्येत अतिव्याप्तिः दोषः। एवं घटिकः घटेन तरति घटिकः, नौ द्व्यचः ठन् इति ठन् प्रत्ययः कर्तव्यः। ठन् प्रत्ययः कस्मात् भवति? द्व्यचः द्व्यच्कात् भवति। इदानीं घट अकारस्य एकत्वेन द्व्यच्कत्वाभावेन ततः ठन् प्रत्ययः न भवेत्, अर्थात् अव्याप्तिः दोषः। एवं रीत्या अतिव्याप्तिः अव्याप्तिश्च वर्णानाम् एकत्वे द्रव्यवच्चोपचाराः इति। द्रव्यवत् व्यवहाराः भवन्ति इति। एकः घटः, अनेके जनाः, युगपत् एकेन घटेन बहु कार्यं कर्तुं नैव प्रभवन्ति। नाम एकेन घटेन युगपत् बहवः जल आहरणादिकं कर्तुं न प्रभवन्ति। एवमेव वर्णस्य एकत्वेन अकारादि व्यक्तेः एकत्वेन बहवः युगपत् अकारम् उच्चारयितुं न प्रभवन्ति, न प्रभवेयुः इति तृतीयः दोषः प्रदर्शितः। एवं एकत्ववादिना कति दोषाः दर्शिताः? त्रयः दोषाः। एवं रीत्या दोषत्रयम् एकत्वपक्षे प्रदर्शितम्। स च दोषः, प्रथमः दोषः एकत्ववादिना वार्यते विषयेन नानालिङ्गकरणात् सिद्धम् इति। विषयेन इति यद्यपि तृतीयान्तं तथापि अधिकरणस्य करणत्वविवक्षया तृतीया विभक्तिः।
एवञ्च विषयेण इत्यस्य को वार्थः विषये अधिकरणार्थकः तत्र वीप्सापि विवक्षिता अतएव भाष्ये अस्य वार्तिकस्य व्याख्यानं कथं कृतं विषये विषये विषयः नाम सूत्रं प्रतिसूत्रं लिंगं क्रियते नाम अण् इति णकारः क्रियते ण्यत्वं क्रियते का कित्वं क्रियते एवं रीत्या नानालिंगकरणं क्रियते तर्हि किम् आगतं तेन प्रतिसूत्रं लिंगं क्रियते चिह्नं नास्ति अनुबन्धः क्रियते तर्हि किम् आगतम् इति प्रश्नः कर्मण्यन् इति एकं सूत्रम् आतोनुपसर्गे कः इति एकं सूत्रं चरेष्टः इति अपरं सूत्रं सूत्रत्रयेपि सूत्रत्रयेण त्रयः प्रत्ययाः विहिताः त्रिषु प्रत्ययेषु अकारः एक एव शिष्यते परन्तु नानालिंगकरणं तत्र दृश्यते कुतः एकैकस्मिन् प्रत्यये एकैकः अनुबन्धः किमर्थः यदि अनुबन्धत्वप्रयुक्तकार्यसाङ्कर्यं स्यात् तर्हि कर्मण्यन् इति सूत्रस्य स्थाने कर्मणि कण्ट् इत्येव ब्रूयात् तर्हि कर्मणि कण्ट् कित्वं टेत्वं णत्वं त्रयमपि यदि अकारस्य कित्वप्रयुक्तकार्यं टेत्वप्रयुक्तकार्यं णत्वप्रयुक्तकार्यमपि यदि स्यात् तर्हि प्रतिसूत्रं प्रत्यये नानालिंगकरणं व्यर्थं स्यात् तत् व्यर्थं सत् किं ज्ञापयति नानुबन्धसंकरः अनुबन्धत्वप्रयुक्तकार्यसाङ्कर्यं नास्ति इति ज्ञापयति एवञ्च ज्ञापनेन एकत्ववादिना अनुबन्धसंकरः इति यः दोषः प्रदर्शितः स च दोषः इदानीं परिहृतः एकदेशी ज्ञापकत्वं विघटयति कथं शल्यकदृष्टान्तं ददाति शल्यकवत् सः किं वदति नैतदस्ति ज्ञापकम् इत्संज्ञा प्रकृत्यर्थम् एतत् स्यात् इति तत्र यथा शल्यकः शल्यकदृष्टान्तः प्रदर्शितः शल्यकः नाम कंटकतुल्य रोमभिः युक्तः कश्चन मृगः भवति पंचनखः मृगः भवति तत्र शल्यकवत् इत्युक्तम् अर्थात् यथा शल्यकः कंटकतुल्य रोमयुक्तः भवति तथा अकारोऽपि वा न दृष्टान्तः द्विधा वर्तते अन्वय दृष्टान्तः व्यतिरेक दृष्टान्तः यदि दृष्टान्ततुल्यं भवति तर्हि अन्वय दृष्टान्तः प्रकृते व्यतिरेक दृष्टान्तः यथा शल्यकः कंटकतुल्य रोमयुक्तः भवति न तथा अकारः अर्थात् यदि कर्मणि कण्ट् इत्युच्यते तर्हि अनुबन्धानाम् इत्संज्ञा कार्या हलाम् इत्संज्ञा हलञ्चम् इति सूत्रेण अंचस्य वा भवति लशक्वतद्धिते इत्यादिभिः आदिमस्य वा भवति आद्यस्य वा भवति इदानीं यदि कण्ट् इत्युच्यते मध्यस्थानां
అనుబంధానాం ఇత్సంజ్ఞా న భవేత్. అతః నానాలింగకరణం సార్థకమేవ. నానాలింగకరణస్య వైరుధ్యం నాస్తి. యది వైరుధ్యం నాస్తి కథం తస్య జ్ఞాపకత్వం ఇది పునః ఏకదేశినః ప్రశ్నః. ఏకత్వవాది పునః అన్యేన ప్రకారేణ జ్ఞాపకాంతరేణ అముం దోషం వారయతి. కథం? పూర్వం కిముక్తం? విషయేన నానాలింగకరణాత్ సిద్ధం. ఇదానీం విషయేన ఇత్యస్య స్థానే పునః పునః ఇతి సంయోజితం. పునః పునః నానాలింగకరణాత్ అనుబంధత్వ ప్రయుక్త కార్య సాంకర్య దోషః నాస్తి ఇతి. కుత్ర? ప్రాగ్దేవ్యతోన్ అన్విధాయకం సూత్రం. అన్విధాయకం న అధికార సూత్రం. అన్ ఇది ఉత్తరసూత్రేషు అధిక్రియతే, ఉత్తరసూత్రైః అన్విధీయతే. ప్రాగ్దేవ్యతోన్ ఇది. తతః అన్యత్ సూత్రం వర్తతే శివాదిభ్యోన్. ప్రాగ్దేవ్యతోన్ ఇత్యత్ర యోయం అనుబంధః శివాదిభ్యోన్ ఇత్యత్రాపి స ఏవ అనుబంధః. పునః పునః అనుబంధాః క్రియంతే. కిమర్థం? పునః పునః అనుబంధకరణం వ్యర్థం సత్ జ్ఞాపయతే అనుబంధత్వ ప్రయుక్త కార్య సాంకర్యం నాస్తి ఇతి. ఏవం రీత్యా ప్రథమః దోషః ఏకత్వవాదినా పరిహృతః. ఏకత్వవాది పునః వదతి పునః పునః నానాలింగకరణాత్ సిద్ధం ఇత్యస్యైవ జ్ఞాపకత్వం మాస్తు. తదపి జ్ఞాపకం భవతి. నానాలింగకరణం నామ విషయేన నానాలింగకరణం తదపి జ్ఞాపకం భవతి, జ్ఞాపనాయ కల్పతే. తరిహి ఏకదేశీ వదతి పూర్వం మయా ఉక్తం కిల తత్ర కిముక్తం? శల్యక దృష్టాంతః ప్రదర్శితః. కంటకతుల్య రోమయుక్తః యథా శల్యకः భవతి తథా అకారः నైవ భవతి ఇతి. తరిహి తస్య జ్ఞాపకత్వం నాస్తి ఇతి. నానాలింగకరణం విషయే విషయే నానాలింగకరణం ఆవశ్యకం ఇతి కిల మయా ఉక్తం. తరిహి భవతా కిముచ్యతే? పునః జ్ఞాపకతాం సాధయతి, భవాన్ సాధయతి, కథం సంగచ్చతే ఇది ప్రశ్నః ఆపతితః. తరిహి ఏకత్వవాది వదతి అత్ర విషయేన నానాలింగకరణాత్ సిద్ధం ఇత్యత్ర జ్ఞాపకేన దోషః న పరిహ్రియతే కింటు లోక న్యాయేన లోక దృష్టాంతేన మయా పరిహ్రియతే. కథం? పశ్యంతు. ఇహ జటిలో భవ, ఇహ ముండో భవ, ఇహ వినీతో భవ, ఇహ శిఖీ భవ. ఏకం వ్యక్తిం ఉద్దిశ్య జటిలో భవ, ముండో భవ, శిఖీ భవ. దేవాలయం ప్రతి గచ్చతి, తత్ర ఉచ్యతే శిఖీ భవ, అన్యత్ర ముండో భవ ఇతి. యత్ర యద్గుణకః తత్ర తద్గుణక ఏవ భవేత్ ఇతి. ఏవం రీత్యా యత్ర ప్రత్యయే యః ప్రత్యయః యస్మిన్ సూత్రే యద్గుణకః తత్ర లౌకిక దృష్టాంతేన తద్గుణక ఏవ భవతి నతు అన్యగుణకః. ఏవంచ నానాలింగకరణేపి విషయే విషయే నానాలింగకరణేపి అనుబంధత్వ ప్రయుక్త సాంకర్య దోషః అనుబంధత్వ ప్రయుక్త కార్య సాంకర్యం నాస్తి ఇతి ద్వితీయః దోషః ప్రథమః దోషః పరిహృతః. ఏకత్వవాది
द्वितीयं दोषं परिहरति। द्वितीयः दोषः कः? एकाजनेकाज्ग्रहणेषु च अनुपपत्तिः इति। अतिव्याप्तिः प्रदर्शिता, अव्याप्तिरपि प्रदर्शिता। प्रथमतः अव्याप्तिः परिह्रियते। कुत्र अव्याप्तिः? घटिकः घटेन तरति, तत्र ठन् प्रत्ययः न भवेत् इति। नौ द्व्यचः ठन्, अयम् एकाच् भवति, द्व्यस्त्वं नास्ति, अतः ठन् प्रत्ययः न भवेत् इति। अयं दोषः लौकिक दृष्टान्तेन परिह्रियते। कथं परिह्रियते? सप्तदश सामिधेन्यः भवन्ति इति। त्रिः प्रथमाम् अन्वाः, त्रिः उत्तमाम् इति। सप्तदश सामिधेन्यः भवन्ति। सामिधेन्यः नाम समिधाधानकरणभूताः रुचः विकृतियागे त्रयोदश, तेषां सप्तदशत्वम् अपेक्ष्यते, तासां सप्तदशत्वम् अपेक्ष्यते रुचां। कथं त्रयोदश रुचः सप्तदश सामिधेन्यः इत्युच्यते? इत्युक्तौ त्रिः प्रथमाम् अन्वाः आवृत्तिः क्रियते। प्रथमां त्रिः त्रिवारम् आवृत्तिः, अंत्यस्यापि त्रिवारम् आवृत्तिः, आहत्य सप्तदश सामिधेन्यः। एवं रीत्या प्रकृतेऽपि आवृत्तिः क्रियते। घट अयमेकः अकारः, अयमेकः अकारः, एकः एकः नाम द्वित्वं, द्व्यस्त्वं, द्व्यस्त्वम् आगतं, नौ द्वेचष्ठन् इति ठन् प्रत्ययः सिद्ध्यते। अव्याप्तिः वार्यते। अव्याप्तिः वारिता, परन्तु अतिव्याप्तिः तदवस्थैव किल। किरिणा गिरिणा इत्यत्र तत्र अतिव्याप्ति वारणं कथं? तत्र अतिव्याप्तिः कथं इत्युक्तौ नौ तत्र सावेकाचः तृतीयादिर्विभक्तिः इति किल उक्तं। सावेकाचः तृतीयादिर्विभक्तिः इत्यनेन उदात्तत्वं प्राप्नोति इति। एकास्त्वात् सः दोषः वार्यते लौकिकदृष्टान्तेन। कः लौकिकदृष्टान्तः दत्तः? तत्र किमुक्तं? लोकतः यथा ऋषिसहस्रम् एकां कपिलाम् एकैकशः सहस्रकृत्वः दत्वा तया सर्वे ते सहस्रदक्षिणाः सम्पन्नाः इति। सहस्र ऋषयः, ऋषीणां सहस्रं सहस्र ऋषयः कर्मधारयः, सहस्र दक्षिणाः, सहस्रं दक्षिणाः येषां ते सहस्र दक्षिणाः। कति गावः वर्तन्ते? एकैव। कति ऋषयः वर्तन्ते? सहस्रं ऋषयः। एकां कपिलां गां वित्तेन क्रीत्वा एकैकस्मै सहस्रवारं दत्वा ते सहस्रं ऋषयः सहस्रदक्षिणाः सम्पन्नाः। एवमेव प्रकृतेऽपि मुख्यस्य एकास्त्वस्य सहस्र गोदानेन यत् फलं लभ्यते तत् फलं तैः लब्धम्। एवमेव अत्रापि घट इत्यत्रापि इत्यादावपि मुख्यस्य एकास्त्वस्य बाधकम् अनेकास्त्वम्, अनेकास्त्वेन मुख्यम्
ఏకాస్త్వం బాధ్యతే ఏవంచ ద్వితీయः దోషः अपि परिहृतः అత్ర లౌకిక దృష్టాంతే ఏకైకశః ఇత్యుక్తం సంఖ్యైకవచనాచ్చ వీప్సాయాం इति किल सूत्रं संख्यैकवचनात् वीप्सायां शप्रत्ययः भवति द्विषः द्वौ द्वौ ददाति द्विषः एवमेव एकैकं ददाति किं वक्तव्यम् एकशः यदि शप्रत्ययः न भवति तर्हि एकैकं परंतु इदानीं अत्र भाष्ये किं प्रयुक्तम् एकैकशः नाम वीप्सा द्योतकः शप्रत्ययोऽपि वर्तते एवं द्विरुक्तिरपि वर्तते कथं नाम वीप्साद्योतकानां बाहुल्यं दोषाय न कल्पते इति बहुत्र बहुवारं तत्र तत्र ग्रन्थेषु उपलभ्यते एवञ्च एकैकशः एकैकम् एकशः इति शब्दत्रयम् अत्र तत्र दृश्यते इदं प्रयोजनं फलं भवति एवं रीत्या दोषत्रयं दोषद्वयं परिहृतं दोषत्रये तृतीयः दोषः कः भवति द्रव्यवच्चोपचाराः इति द्रव्यवत् व्यवहाराः भवन्ति इति सत्यं द्रव्यवत् व्यवहाराः परन्तु द्रव्यवदेव द्रव्यवत् व्यवहाराः भवन्ति इति मयापि उच्यते कथं भवता किमुक्तम् एकेन घटेन युगपत् अनेके जलाहरणादिकं कर्तुं न प्रभवन्ति सत्यं परन्तु एकेनैव घटेन युगपत् अनेके किं कुर्वन्ति पश्यन्ति स्पृशन्ति तत्र किमपि लिखन्ति किमपि किमपि कर्तुं प्रभवन्ति तत्रापि एक एव घटः युगपत् बहवः अनेकानि कार्याणि तत्र कर्तुं प्रभवन्ति एवमेव प्रकृतेऽपि एक एव अकारः एक एव एकम् अकारं युगपत् अनेके उच्चारयितुं प्रभवन्ति अतः द्रव्यवच्चोपचाराः इति दोषोऽपि नास्ति एवं रीत्या एकत्ववादिना त्रयः दोषाः परिहृताः एवञ्च एतावता किं सिद्धं वर्णानाम् एकत्वं सिद्धं व्यक्तिपक्षे यदि वर्णानाम् एकत्वं तर्हि वर्णानाम् एकत्वं नाम व्यक्तिस्फोटः तर्हि अस्य च्वौ इत्यादिः यः अनुवृत्तिनिर्देशः वर्तते तत्र वर्णानाम् एकत्वेन सवर्णग्राहकत्वं सिद्ध्यति अग्राहकत्वरूपदोषः नास्ति इति वर्णैकत्ववादिनः अभिप्रायः।